નમસ્કાર મિત્રો જય માતાજી કોઈ પણ પ્રકારમાં બંધન રહેલ હોય તો આ દિવ્ય સ્ત્રોત્રનો પાઠ સાંભળવા માત્રથી બધા જ પ્રકારના બંધનોમાંથી મુક્ત થાય તો એવું આ દિવ્ય સ્ત્રોત્રનો પાઠ કરીએ ઓમ અથ બંદી મોચન સ્તોત્રમ ઓમ શ્રી સ્ત્રોત્રી મોચન સ્ત્રોત્ર મંત્ર્ય कण्वऋषिः तिष्ठुप्छन्दः ह्रीं बीजं हूं किलकं मम बन्दिमोचनार्थं जपे पाठे विनियोगः ॐ ह्रीं ह्रूं बन्दिदेव्यै नमः इति मन्त्रस्य मन्त्रम् अष्टोत्तरशतं जपः बन्दिदेवीं नमो नमः ॐ बन्दीदेवीं नमस्कृत्य वरदाभयशोभितां तद्ग्रह्यां शरणं गच्छे शीघ्रं मोक्षं ददातु मे बन्दीकमलपत्राक्षी लोहशृङ्खलभञ्जिनी प्रसादं कुरु मे देवी शीघ्रं मोक्षं ददातु मे त्वं तुम बन्दि त्वं महामाया त्वं दुर्गा त्वं सरस्वती त्वं देवी रजनी चैव शीघ्रं मोक्षं ददातु मे संसारतारिणीं बन्दी सर्वकामप्रदायिनी सर्वलोकेश्वरी देवी शीघ्रं मोक्षं ददातु मे त्वं ऋस्त्वमीश्वरि त्वं देवी ब्रह्माणि ब्रह्मवादिनीं त्वं वैकल्पक्षयं कर्त्री शीघ्रं मोक्षं ददातु मे देवी धात्री धरित्री च धर्मशास्त्रार्थभाषिणी दुस्वाम्बरागिणी देवी शीघ्रं मोक्षं ददातु मे नमोस्तुते महालक्ष्मी रत्नकुण्डलभूषिते शिवस्यार्धाङ्गिनी चैव शीघ्रं मोक्षं ददातु मे नमस्कृत्य महादुर्गाम् भयादुत्तारिणीं शिवां महादुःखहरां चैव शीघ्रं मोक्षं ददातु मे इदं स्तोत्रं महापुण्यं यः पठेत् नित्यमेव च सर्वबन्धविनिर्मुक्तौ मोक्षं च लभते क्षणात् ॐ बन्दीदेवीं नमस्कृत्य वरदाभयशोभितां तद्गृह्यां शरणं गच्छे शीघ्रं मोक्षं ददातु मे बन्दीकमलपत्राक्षी लोहशृङ्खलभञ्जिनीं प्रसादं कुरु मे देवी शीघ्रं मोक्षं ददातु मे त्वं बन्दि त्वं महामाया त्वं दुर्गा त्वं सरस्वती त्वं देवी रजनी चैव शीघ्रं मोक्षं ददातु मे संसारतारिणीं बन्दी सर्वकामप्रदायिनी सर्वलोकेश्वरी देवी शीघ्रं मोक्षं ददातु मे त्वं त्वं देवी ब्रह्माणि ब्रह्मवादिनीं त्वं वैकल्पक्षयं कर्त्री शीघ्रं मोक्षं ददातु मे देवि धात्री धरित्री च धर्मशास्त्रार्थभाषिणी दुस्वाम्बरागिणी देवी शीघ्रं मोक्षं ददातु मे नमोस्तुते महालक्ष्मी रत्नकुण्डलभूषिते शिवस्यार्धाङ्गिनी चैव शीघ्रं मोक्षं ददातु मे नमस्कृत्य महादुर्गाम् भयादुत्तारिणीं शिवां महादुःखहरां चैव शीघ्रं मोक्षं ददातु मे इदं स्तोत्रं महापुण्यं यः पठेत् नित्यमेव च सर्वबन्धविनिर्मुक्तौ मोक्षं च लभते क्षणात् ॐ बन्दीदेवीं नमस्कृत्य वरदाभयशोभितां तद्गृह्यां शरणं गच्छे शीघ्रं मोक्षं ददातु मे बन्दीकमलपत्राक्षी लोहशृङ्खलभञ्जिनी प्रसादं कुरु मे देवी शीघ्रं मोक्षं ददातु मे त्वं बन्दि महामाया त्वं दुर्गा त्वं सरस्वती त्वं देवी रजनी चैव शीघ्रं मोक्षं ददातु मे संसारतारिणीं बन्दी सर्वकामप्रदायिनी सर्वलोकेश्वरी देवी शीघ्रं मोक्षं ददातु मे त्वम्रिस्त्वमीश्वरि त्वं देवी ब्रह्माणि ब्रह्मवादिनी त्वं वैकल्पक्षयं कल्पक्षयं कर्त्री शीघ्रं मोक्षं ददातु मे देवी धात्री धरित्री च धर्मशास्त्रार्थभाषिणी दुस्वाम्बरागिणी देवी शीघ्रं मोक्षं ददातु मे नमो स्तुते महालक्ष्मी रत्नकुण्डलभूषिते शिवस्यार्धाङ्गिनी चैव शीघ्रं मोक्षं ददातु मे नमस्कृत्य महादुर्गम् भयादुत्तारिणीं शिवां महादुःखहरां चैव शीघ्रं मोक्षं ददातु मे इदं स्तोत्रं महापुण्यं यः पठेत् नित्यमेव च सर्वबन्धविनिर्मुक्तौ मोक्षं च लभते क्षणात् ॐ बन्दीदेवीं नमस्कृत्य वरदाभयशोभितां तद्गृह्यां शरणं गच्छे शीघ्रं मोक्षं ददातु मे बन्दीकमलपत्राक्षी लोहशृङ्खलभञ्जिनी प्रसादं कुरु मे देवी शीघ्रं मोक्षं ददातु मे त्वं तुम बन्दी त्वं महामाया त्वं दुर्गा त्वं सरस्वती त्वं देवी रजनी चैव शीघ्रं मोक्षं ददातु मे संसारतारिणीं बन्दी सर्वकामप्रदायिनी सर्वलोकेश्वरी देवी शीघ्रं मोक्षं ददातु मे त्वमरिस्त्वमीश्वरि त्वं देवी ब्रह्माणि ब्रह्मवादिनीं त्वं वैकल्पक्षयं कल्पक्षयं कर्त्री शीघ्रं मोक्षं ददातु मे देवी धात्री धरित्री च धर्मशास्त्रार्थभाषिणीं दुस्वाम्बरागिणी देवी शीघ्रं मोक्षं ददातु में नमोस्तुते महालक्ष्मीं रत्नकुण्डलभूषिते शिवस्यार्धाङ्गिनी चैव शीघ्रं मोक्षं ददातु मे नमस्कृत्य महादुर्गां भयादुत्तारिणीं शिवाम् महादुःखहरां चैव शीघ्रं मोक्षं ददातु मे इदं स्तोत्रं महापुण्यं यः पठेत् नित्यमेव च सर्वबन्धविनिर्मुक्तौ मोक्षं च लभते क्षणात् હેવિતિશ્રીદ્રયામલે બંધીમોચન સ્ત્રોત્ર સંપૂર્ણ ઓમ નમયતી જે કોઈ મનુષ્ય આ પાઠ નિત્ય સાંભળે અથવા નિત્ય આ સ્તોત્રનો પાઠ કરે તો સર્વ પ્રકારના બંધનોમાંથી મુક્ત થાય છે અને મોક્ષની પ્રાપ્તિ થાય છે ઓમ નમયતી